विश्वते शिवाङ्गिरिकृतां गुरुवादिवंशे पुरुषं जगतो शिवेन वदिसात्वादिदेहाच्छाकदामसि यमानः सर्वमिज्जगतयक्ष्मकं सुमना असतो अध्यवोचनविदत्तात् प्रथमो दैव्यादिषको अजीरुश्च सर्वाणां जम्भयन् सर्वाणां दयादुधान्यः अभव्यस्ताम्रो अरुणरुणभद्रस्वमङ्गलः ये देवागम रुद्रा अभिजादिच्युरास्तर सर्वा वैशाखिंहेण जीमहे असव्या वदत्मजनीरग्रीवो विलोकितः उदैनं गोपा अभिनन्दनचन्द्रहार्यः उदैनं विश्वाभूतानसदृष्टान्मणयाजिनः नमो अस्तरीरग्रीवाय सहस्राक्षाभिनिर्विधे अध्वये अस्य सत्त्वानो हिन्देभ्यो नमः तं जगन्मनस्वमोहयोरात्मयोग्याम् याश्च देहस्तैषोत्तराता भगवोपा अहदत्यपनित्यपुं सहस्राभिनिर्वेदिषे निषेधि दुर्यानामुखाशिवानश्वनाभव विच्छम्भरत्वभक्तिनाभिधर्यापाणमागुमुदा अनेकन्दस्येषम आहुरस्य ऋषिङ्गलिः याते हेकर्मेणस्तवहस्ते भगवोपवेदनो मयात्मान् विश्वदस्वयज्ञया हरिपूजा नमस्ते अस्माभिधायानादनाय दृष्टवे उभाभ्यामुदरे नमो बाहुभ्यां तवदन्वने हरिदेवन्वनो हेदयस्मान् प्रणत्यदृश्यतः अभयविष्टवारे अस्मन् हेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरां जगाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवेशेनान्ये दिशाञ्चवदले नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्रिदेवते अधीनां पतये नमो नमो भद्रकाय दिव्याजनेन्द्राणां पतये नमो नमो हरिकेशायोपवीतिने कृष्णानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याचवनानां पतये नमो नमः रोहिताभ्यस्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो हन्तये वाणिवस्पता योषधीनां पतये नमो नमो उच्चेध्वजाय चन्दगते भक्तीनां पतये नमो नमः कृष्णगीता यथावते तत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः कुबुधाय निभिङ्गिने स्तेनानां पतये नमो नमः निभिङ्गिने हिषपते रस्तनानां पतये नमो नमो वञ्जते परिवञ्जते स्थायूनां पतये नमो नमो चेरवे परिचरायारण्यानां पतये नमो नमः सुतादिभ्यादिभागं सत्यान् मुष्टतां पतये नमो नमो स्वध्वानत्तञ्जरव्यप्रगृहाणां पतये नमो नमः उष्णेशिवे गिरिजराय पुरुषाणां पतये नमो नमः सुभद्रासम्भाविभ्यश्च नमो नमः आसम्भावेभ्यः प्रतिरथानेभ्यश्च नमो नमः आदित्यभ्यः विजयभ्यश्च नमो चित्रादिभ्यश्च नमो नमः आशीनेभ्यश्च यानेभ्यश्च नमो नमः स्वभ्यः जाग्रभ्यश्च नमो नमः तिष्ठभ्यः भावभ्यश्च नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः अश्वेभ्यः अश्वपतिभ्यश्च नमः नमः आज्ञापिनीभ्यः विद्युदेभ्यश्च नमो नमः गणाभ्यश्च कुम्भकेभ्यश्च नमो नमः वृश्चेभ्यः वृश्चपतिभ्यश्च नमो नमः भागेभ्यः भागपतिभ्यश्च नमो नमो गणेभ्यः गणपतिभ्यश्च नमो नमः विरूपेभ्यः विश्वरूपेभ्यश्च नमो नमो महद्भ्यः शुम्भकेभ्यश्च नमो नमो रथिभ्यः रथेभ्यश्च नमो नमः रथेभ्यः रथपतिभ्यश्च नमो नमः सेनाभ्यश्च सेनानिभ्यश्च नमो नमः शत्रुभ्यः सङ्ग्रहेभ्यश्च नमो नमः सख्यभ्यः रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः भूमिष्ठेभ्यः निषादेभ्यश्च नमो नमः निषिभ्यः मन्मथुभ्यश्च नमो नमः मृगयुभ्यश्वरिभ्यश्च नमो नमः शक्तिस्वपतिभ्यश्च नमः नमो भवाय रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सुधिकण्ठाय च
भक्तपर्दिने जव्युक्तकेशाय नमः सहस्राक्षाय जगधन्मने जनमो गिरिशाय जगविष्टाय जनमो मेरुत्तमाय जयसुमते जनमो ह्रस्वाय नमः पराय जनमो गृहदे गवर्धीयते जनमो रुद्राय नमः नमः अग्र्याय च प्रथमाय जनमः आसवेता ईराय जनमः शिवे जनमो विक्षेत्र हरिकेशेत्र नमस्काराय नमः शम्भवे नमः नमश्चन्दनाय मयस्कराय नमः नमस्तीर्थाय पूजाय नमः कार्याय भार्याय नमः प्रतरणाय स्वातरणाय नमः आचार्याय भाग्याय नमः शिष्याय जगेन्याय नमः शिवत्याय वाक्याय ओम नमः हिरण्याय वज्राय नमः त्रिपुंशराय क्षयणाय नमः कपर्दिने पुरस्पये नमः कोष्याय चतुर्याय नमः भक्त्याय जगेन्याय नमः स्वाध्याय करेशाय नमः एकव्याय नमः पायुभव्याय यस्याय नमः शिष्याय हरित्याय नमः लोक्याय भक्त्याय नमः मूर्त्याय सूर्याय नमः पर्याय नमः सत्याय नमः गुरमाणाय विष्णुते नमः आक्षिदने चक्रकृदने नमः भक्तिरेभ्य देवानामीभयेभ्यो नमः निक्षीणकेभ्यो नमः विजयमृत्येभ्यो नमः निरहतेभ्यो नमः निवृत्तेभ्यः नाभे अन्धकस्वजेन त्वन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्वादो मूले भाग्यञ्जनामतो या ते रुद्रश्वा तनो शिवा विश्वा वैभवी शिवा रुद्रस्य वैभवी वयानाम्रो जीवसे शिवाकुं रुद्राय नमसे नमर्तने जगत्प्रियाय प्रवदामहे मतिं यथा नस्तवदत्युवदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातरम् मृडानारुद्धातनामयस्वदुज्जगत्प्रिया गणमधाविधेमते यच्चं जगात् समन्वाहिते विदातदस्याः तमस्त्रप्रणीतौ मानो महान्तमतमानो अद्भुतं मानवक्षं प्रभमानवक्षितं मानो निवृत्तमे संयुज्यमे यज्ञान्त्रं च मे शूश्च मे प्रभूश्च मे शीलं च मे रजश्च अतं च मे अमतं च मे यक्ष्मं च मे नामयश्च मे जीवादश्च मे दीर्घायुत्वं च मे आनमित्रं च मे भयं च मे सुखं च मे सुगनं च मे शोषा च मे सुगिरं च मे ओम मूर्त मे सुन्दृता च मे भयश्च मे रसश्च मे कृतं च मे मधु च मे सज्जिश्च मे सदैविश्च मे कृषिश्च मे पुष्टिश्च मे चैत्रं च औद्धत्यं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णं च मे पूर्णं च मे किरिश्च मे कुर्यवान् च मे नं च मे चिश्च मे बृहश्च मे यमाः च मे माघाः च मे चिराश्च मे भुक्ताश्च मे धर्माश्च मे गुरुभूमाश्च मे मधुराश्च मे प्रियंगश्च मे नमश्च मे श्यामाकाश्च मे नीलाकाश्च मे ओम अस्माच मे भक्तिदाच मे जयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतिश्च मे हिरण्यं जयश्च मे शीलं च मे प्रभुश्च मे श्यामं च मे लोहं च मे कृष्ण आवश्च मे लीलभृश्च ममोषधश्च मे कृष्णभज्यं च मे कृष्णभज्यं च मे ग्राम्या च मे पशव आरण्या च विज्ञेन कल्पन्ताम् वृक्षं च मे बुद्धिश्च मे भूतं च मे भूतिश्च मे वसुज मे वसुदिश्च मे कर्म च मे शक्तिश्च मे भक्ष मदेवश्च मधुश्च मे गतिश्च मे ओम अग्निश्च महेन्द्रश्च मे स्वामश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे भूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे पस्था च महेन्द्रश्च मे भाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे मरुदश्च महेन्द्रश्च मे विश्वेश्च मे देवानीन्द्रश्च मे पृथिवी च महेन्द्रश्च मे दक्षिण च महेन्द्रश्च मे जीवश्च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे ओम अग्निश्च मे रत्निश्च मे धाभ्यश्च मे धूमश्च मे उमाग्निश्च मे विभागश्च मे ऐन्द्रवायवश्च मे मणिग्रामवरुणश्च आश्विनश्च मे मधुप्रस्थानश्च मे शुक्रश्च मे वन्दे च महाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे अग्रहाश्च मे चित्राभ्याश्च मे इन्द्राद्यश्च मे मरुत्पदीयाश्च मे महेन्द्रश्च मे आदित्य
मे हृदश्च मे हार्यो जनश्च मे ओम कृष्णश्च मे बलिश्च मे वेदिश्च मे दिव्याश्च मे सुनिश्च मे धर्मश्च मे लाभाश्च मे सर्वश्च मे उपरमाश्च मे विषमणीश्च मे द्रोणकलशश्च मे वाह्यज्ञानश्च मे भूतवृक्षमहाधवयश्च आत्मीयेन्द्रश्च मे हविर्भाश्च मे गृहाश्च मे सदश्च मे राजाश्च मे प्रजनाश्च मे अवभृतश्च मे सदाकारश्च मे ओम अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वभेदश्च मे पृथिवीश्च मे दिविश्च मे द्युश्च मे षट्परीरङ्गुलयोगिश्च मे यज्ञेन कल्पन्तामुश्च मे साधक मे स्वामश्च मे आप्यायस्व समे कृते विश्वतस्वमवृष्टियं दधावायस्य सङ्गते क्षीरेण स्नपयामि ओम आप्यायस्व समे कृते विश्वतस्वमवृष्टियं दधावायस्य सङ्गते ऋषभेश्वराय नमः क्षीरस्नानं समर्पयामि आमोष्टावयभुस्तानमूर्ते दुधातन महेरणा विरक्षते रोमस्सोरमूलतस्य बालेते हरः उद्दीर्घमातरः अस्माकमिन्द्रं रोयुज्यक्षया विरन्वः आभो जनयथा जनः ॐ दक्षिणोरापुणीमहे मातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातुभेदजं शन्नोऽस्त्वशिवदे शब्दिविष्पदे ॐ शान्तिः सहस्रशीर्षा पुरुषः सहस्रपाद सदामिं विश्वदानुत्वा अत्यधिष्ठत्तशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यज्ञभव्यम् उदामृतत्वस्येषाणः यदन्नेनाधिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च भूरिशः आदो सरिष्टा भूतानि विपादस्यामृतं दिवे विपादोतमये पुरुषः पादोस्येहा भवात्मनः ततो विश्वं यक्रामद साधनानसरे अभि तस्मात् विराजजागता विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भोगवतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मशरद्दविः सप्तास्यासन् परिधियः त्रिसप्तसमिधः पुराः देवा यज्ञं कुर्वाणाः अभद्रं पुरुषं वसुं तं यज्ञं परिदिश प्रोक्षन्नो पुरुषं ध्यानमुत्कृतः तेन देवा यजन्ता साध्यानुजगस्तये तस्माज्जिज्ञास्वर्बहुलः अतः सामानयज्ञरे छन्दागुंसयज्ञरे तस्मात् यजस्तस्मादजागता तस्मादस्वा अजागन्ता ये केचो भयातुरः बाबो हयज्ञरे तस्मात् यत्पुरुषं यदभुः अधिभाव्यकल्पयन् मुखङ्गिमस्यतौ बाहो बाहो रूपादारित्येते ब्राह्मणोऽस्य प्रमासीत् बाहुराजन्यकृतः रोदोदरस्य हस्तैश्वरः अभ्यागं भोक्ताजागता चन्द्रमामनफलजातः चक्षुः सूर्यो अजागता मुखादिग्रश्चाग्निश्च प्राणात् वायुरजागता आज्ञा आसीदुत्तरिक्षं ईर्ष्णो ज्योतिषवर्तता अभ्याङ्गोदद्यश्रोत्रात् तथा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यनन्दमस्तु काले सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा अभिवदङ्गिरास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् विधर्षवस्वरः तमेवं विद्वान् अमृतैः भवति पन्थायनाय विद्यते यज्ञेन युक्तमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानसजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यस्तम्भोतः पृथिव्यैरसाच्च विश्वकर्मणः संवर्तताहि तस्य तत्पुरुषस्य विश्वमाजानमध्ये वेदाहमेदं
सर्वाणि कृत्वा अभिवदन्वितास्ते दाताप्रस्ताद्यमुदायार शक्रप्रविद्वान्विनिश्चितस्रः तमेवं विद्वान् अमृतेन भवति नान्यः पन्था अयनाय विद्यते यज्ञेन हेतयेदेवाः तान् धर्माणि पुरमात्यासन् ते हनाकं महिमानसजन्ते ते हनाकं महिमानसजन्ते यत्र पूर्वे साध्यानन्ति देवाः अभ्यस्तम्भोगपृथिवीरसाद्य विश्वकर्मणः संवर्तताहि तस्य त्वष्टाभिजभद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा अभिवदन्वितास्ते दातापुरस्ताद्यमुदाजहार शक्रप्रविद्वान् प्रविश्चितस्रः तमेवं विद्वान् अमृतेन भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्च विगद्धेऽन्तः अयायमानो बहुधा व्यागते तस्य वीरात्पर्याणं वियोनिं मरीचीनां मदनिश्चन्ति वेदतः यो देवेभ्यः आगमति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रजाय ब्राह्मणे ऋजं ब्राह्मं जनयन्तः देवा अग्रे तदप्रवल्ल यत्त्वैवं ब्राह्मणो विद्यात् तस्य देवा धन्वसे ह्रीश्चते लक्ष्मीश्च पत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्ति नव्यात्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा तच्छयोरामहे गातुं यज्ञाय गातुं यज्ञपदये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुभ्यः ऊर्ध्वं यातु भेषजं छन्नो अस्तु विपदे सञ्जुनिष्पदे ॐ शान्तिः अदन्तभञ्जामृतस्नानं करिष्ये ॐ आज्ञानुस्मृतमेते भवाहारस्य सन्नते येन स्नपयामि परिग्रामनाभारतं विष्णोरस्वस्य वाजनः सुरभिराजभारत्प्रधायोगं सुधायोगं वर्णासमयामि वज्रेण भद्रेण सूर्यस्य रश्मिः आज्ञेन स्नपयामि मधुपातानदामिते मधुक्षरं निषिन्तवः माद्येर्मस्तम्भोदधीः मधुनक्तमधुरः मधुमस्ताभिरः ॐ धर्मास्तमयामि शुक्रमहि ज्योतिरसि देवासि देवानस्य विदात्तः तच्चित्रेण भद्रेण वसुसूर्यस्य रश्मिभिः आज्ञेन स्तमयामि मधुमातारुणः माध्येर्मस्ताभिरः मधुनक्तमधुरः मधुमस्ताभिरः मधुज्योतस्तनः मधुमान् भावः स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागं अभाभ्यः शर्करया स्मपयामि या प्रणीया अभरा अपुष्पायाश्च विष्णुनीः बृहस्पतिप्रसूतास्तान मुञ्जं स्वगुंहसः प्रथमेश्वराय नमः शर्करस्नानं समर्पयामि या प्रणीया अभरा अपुष्पायाश्च विष्णुनीः बृहस्पतिप्रसूता ओम या प्रणीया अधरा पुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तानामयं धर्मतः फलोदकेन स्मपयामि కొబ్బరి బొండాలు వేసుకో అజయ్ ఇక్కడ కొబ్బరి బొండాలు పంపించాను హర నమ పార్వతీపతయే హర హర మహాదేవ జ్యూస్ వేసావా
తెస్తాలే ఇచ్చాను పంపించాను అయిన తర్వాత ఫింగర్ వద్దారా అంతా అయిపోయిన తర్వాత ఫింగర్ పెట్టి కొట్టు చెప్పండి ఇది ఫలోదక స్నానం సమర్పయామి. పాట లాస్ట్ పంజర్ పాట పంజర్ పాట
ఓం దేవాయ నమః ఓం శ్రీపదాయ నమః ఓం శ్రీప్రియాయ నమః ఓం శ్వేతోపవేదనే నమః ఓం నాట్యనందగాయ నమః ఓం కింజనీధరాయ నమః ఓం శుభంగణే నమః ఓం హటకేశాయ నమః ఓం హేమభూషణాయ నమః ఓం విష్ణురూపిణే నమః ఓం విఘ్నేశ్వరాయ నమః ఓం విఘ్నేశాయ నమః ఓం శివవాహనాయ నమః ఓం బలప్రియాయ నమః ఓం సమర్హాసాయ నమః ఓం చారుహాసాయ నమః ఓం కరుణ్యణే నమః ఓం నవగ్రహప్రియాయ నమః ఓం వేదసారాయ నమః ఓం వేదసారాయ నమః ఓం మంత్రసారాయ నమః ఓం ప్రత్యక్షాయ నమః ఓం కరుణాగణాయ నమః ఓం శ్రీప్రియాయ నమః ఓం లలామకైకాయ నమః ఓం శివయోగినే నమః ఓం జనాధిపాయ నమః ఓం కారురూపాయ నమః ఓం ఋషేశాయ నమః ఓం విష్ణునందినే నమః ఓం శివజ్వాలాగ్రాహిణే నమః ఓం భద్రాయ నమః ఓం మనగాయ నమః ఓం విజయాయ నమః ఓం ధ్రువాయ నమః ఓం భాగ్యే నమః ఓం శ్వేతాయ నమః ఓం శాశ్వతాయ నమః ఓం ప్రదోష ప్రియరూపిణే నమః ఓం వృషాయ నమః ఓం కుమలధ్వజే నమః ఓం భీమాయ నమః ఓం సిద్ధవర్ణ స్వరూపిణే నమః ఓం సర్వాత్మనే నమః ఓం సర్వవిఖ్యాతాయ నమః ఓం మహానందీశ్వరాయ నమః ఓం నందీశ్వర స్వామి దేవతాభ్యో నమః నానావిధం సమర్పయామి. మైక్ డ్రామా ధనం పెట్టుకో